रामकृष्ण हरी. ओम श्री परमात्मने नमः. अथ करन्यासः. ओम अस्य श्रीमद्भगवद्गीता माला मंत्रस्य भगवान वेदव्यास ऋषिः अनुष्टुप् छन्दः. श्रीकृष्ण परमात्मा देवता असोचानन वसोचस्त्वं प्रज्ञावादांश्च भाषसे इति बीजं सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इति शक्तिः. अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुच इति कीलकं नैनै छिन्दन्ति शस्त्राणि नैनं दहति पावक इत्यङ्गुष्टाभ्यां नमः. न चैनं क्लेदयन्त्यापो न शोषयति मारुत इति तर्जनीभ्यां नमः. अच्छेद्योऽयं दाह्योऽयम् अक्लेद्यो शस्य एव च इति मध्यमाभ्यां नमः. नित्यः सर्वगतः स्थाणुरचलोऽयं सनातन इत्यनामिकाभ्यां नमः. पश्य मे पार्थरूपाणि शतशोथसहस्रश इति कनिष्ठिकाभ्यां नमः. नानाविधानि दिव्यानि नानावर्णाकृतीनि च इति करतलकरपुष्टाभ्यां नमः. इति करन्यासः. इति अथ हृदयादिन्यासः. नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावक इति हृदयाय नमः. न चैनं क्लेदयन्त्यापो न शोषयति मारुत इति शिरसे स्वाहा. अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शस्य एव च इति शिखायैव षट्. नित्यः सर्वगतः स्थाणुरचलोऽयं सनातन इति कवचाय हुम्. पश्य मे पार्थरूपाणि शतशोथसहस्रश इति नेत्रत्रयाय वौषट्. नानाविधानि दिव्यानि नानावर्णाकृतीनि च इति आश्राय फट्. श्रीकृष्णाप्रीत्यार्थे पाठे विनियोगः. ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम्. अद्वैतामृतवर्षिणीं भगवती अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्. नमोऽस्तुते व्यास विशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्ण प्रज्वालितो ज्ञानमयः प्रदीपः. प्रपन्नपारिजाताय स्तोत्रवैत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः. वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं. भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला. अश्वत्थाम विकर्ण घोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैर्रणनदी कैवर्तकः केशवः. पाराशर्यव च सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानककेसरं करिमलः हरिकथा सम्बोधना बोधितं. लोके सज्जन षट्पदैर्हरः पेपीयमानं मुदा भूयात् भारत पंकजं कलिमल प्रध्वंसिनः श्रेयसे. मुखं करोति वाचालं पंगुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्. अथ गीतामाहात्म्यं
य पठेत् प्रयतः पुमान् विष्णो पदमवाप्नोति भयशोकादिवर्जितः गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति पापानि पूर्वजन्मकृतानि च कमलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्बशिस्नानं संसारमलनाशनं गीता सुगीतकर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनि स्मृतं श्रुता या स्वयं पद्मनाभस्य मुखपद्माद्विनि स्मृता भारतामृत सर्वस्वं विष्णुर्वक्त्राद्विनि श्रुतं गीता गंगोदकं पीत्वा मुखपद्मात् पुनर्जन्म न विद्यते सर्वोपनिषदो गाओ दोग्धा गोपालनन्दनः पार्थो वत्स सुधीर्भोक्ता दुग्धं गीतामृतं महत् एकं शास्त्रं देवकी पुत्र गीतमेको देवकी पुत्र एव एको मन्त्रस्य नामानि यानि एको मन्त्रस्तस्य नामानि यानि कर्माप्यक्यन्तस्य देवस्य सेवा अथ ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस् स्तुवन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यन्तन्न विदुः सुरासुरगणा देवाय तस्मै नमः। रामकृष्ण हरी।